ॐ नमः परमर्षिभ्यो नमः परमर्षिभ्यो नमः परमर्षिभ्यः। ॐ नमो ब्रह्मादिभ्यो ब्रह्मविद्या संवृताय कर्तृभ्यो वंशऋषिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। ॐ रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायां पतये नमः। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। ईशादष्टोत्तरशता वेदान्तपठलाशयं मुक्तिकोपनिषद्वेद्यं रामचन्द्रपदं भजेत्। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। श्रीगुरुभ्यो नमः। हरिः ओम्। अथ शुक्लयजुर्वेदीय ब्राह्मणभाग अन्तर्गत मुक्तिकोपनिषत् प्रथमाध्यायं मन्त्रं 26 मुതൽ पारायणम्। इयं कैवल्यमुक्तिस्तु केनोपायेन सिद्ध्यति माण्डूक्यमेकमेवावलम्बं मुमुक्षूणां विमुक्तये। तथाप्यसिद्ध्यं चेज्ञानं दशोपनिषदं पठं ज्ञानं लब्ध्वा चिरादेव मामकं धाम यास्यसि। तथापि दृढता नो चेत् विज्ञानस्याञ्जनासुधा 32 शाखोपनिषदं समभ्यस्य निवर्तय। विदेहमुक्ता विच्छा चेत् 8 पठां तासां क्रमशशान्तिं च शृणु वक्ष्यामि तत्त्वतः। ईशकेन कडप्रश्न मुण्डमाण्डूक्यतित्तिरिः ऐतरेयं च चान्दोग्यं बृहदारण्यकं तथा। ब्रह्मकैवल्यजापाला श्वेताशोऽहं सारुणिः गर्भो नारायणो हंसो बिन्दुर्नादशिरशिखा। मैत्रेयी कौशिकदी बृहज्जापालतापिनी कालाग्निरुद्रमैत्रेयी सुभालक्षुरिमन्द्रिका। सर्वसारं निरालम्बं रहस्यं वज्रसूचिकं तेजोनाधाध्यानविद्या योगतत्त्वात्मबोधकम्। परिव्राट् सीता चूडा निर्वाणमण्डलं दक्षिणा शरभं स्कन्दं महानारायणह्वयम्। तारहरहस्यं रामतपनं वासुदेवं च मुद्गलं शाण्डिल्यं पौङ्गलं भिक्षु महाशारीरकं शिखा। तुरीयातीतस
रुद्राक्षमालिकाम् अव्यक्तयकाक्षरं पूर्णा सूर्यक्ष्यध्यात्ममण्डिका सावित्र्यात्मपाशुपदं परं ब्रह्मावधूतकं त्रिपुरातपनं देवी त्रिपुरा घटभावना हृदयं कुण्डलिनी भस्मा रुद्रागणदर्शनम् तारसामरवहावाक्य पञ्चब्रह्माग्निहोत्रकं गोपालतपनं कृष्णं याज्ञवल्क्यं वराहकम् शाण्ढ्यायन हयग्रीवं दत्तात्रेयं च गारुडं कलिजापाली सौभाग्य रहस्यहृजमुक्तिका एवमष्टोत्तरशतं भावनात्रयनाशनं ज्ञानवैराग्यं पुंसां वासनात्रयनाशनं पूर्वोत्तरेषु विहितः तत्तशान्तिं पुरःसरं वेदविद्याव्रतस्नातः देशिकस्य मुहात् स्वयं गृहीत्वाष्टोत्तरशतं ये पठन्ति द्विजोत्तमाः प्रारब्धक्षयपर्यन्तं जीवन्मुक्ता भवन्ति ते तदत्कालवशादेव प्रारब्धे दुषयं गदे वैदेही मामकी मुक्तिं यान्ति नास्तत्र संशयः सर्वोपनिषदं मध्ये सारमष्टोत्तरं शतं सगत्श्रवणमात्रेण सर्वौखानिकर्न्दनम् मयोपदिष्टं शिष्याय तुभ्यं पवननन्दन इदं शास्त्रं मयाधिष्टं गुह्यम् अष्टोत्तरं शतम् ज्ञानदो अज्ञानदो वापि पठतां बन्धमोचकं राज्यं देयं धनं देयं याचतः कामपूरणम् इदमष्टोत्तरशतं न देयं यस्य कस्यचित् नास्तिकाय कृतघ्नाय दुराचाररताय वै मद्भक्तिविमुखायापि शास्त्रग्रन्थेषु मुख्यते गुरुभक्तिविहीनाय दातव्य न कदाचन सेवापराय शिष्याय हितपुत्राय मारुते मद्भक्ताय सुशीलाय कुलीनाय सुमेधसे सम्यक् परिषदाधव्यम् एवम् अष्टोत्तरं शतम् यः पठेत् शृणुयादपि समामेति न संशयः तदेतत् ऋजा अभ्युक्तं विद्याः वै ब्राह्मणा जगामाः गोपाय मां शिवदिष्टेऽहमस्मि असूयकाय अनृजवेषढाय मामा ब्रूय वीर्यवती तदास्याम् यमेव विद्या श्रुतमप्रमत्तं मेधाविनं ब्रह्मचर्यापपन्नं तस्मै उपसन्नाय सम्यक् परीक्षदद्यात् वैष्णवीमात्मनिष्ठादि अदहैनं श्रीरामचन्द्रं मारुतिः पप्रच्छ ऋग्वेदादिविभागेन पृथक् शान्तिम् अनुभ्रूहीते सहोवाच श्रीरामः ऐतरेयककौशीकदी नादबिन्दु आत्मप्रबोधः निर्वाणमुत्कलाक्षयमालिकां त्रिपुरा सौभाग्यबहुहृजानां हृत्वेदगधानां दशसंज्ञकानां
उपनिषदां वाक्मे वनसीदि शान्तिः ईशावास्य बृहदारण्यः जाबालहंस परमहंसः सुबालमन्द्रिका निरालम्बा त्रिशिगी ब्राह्मणा मण्डल ब्राह्मणाद्वय तारकपौङ्गलं भिक्षुतुर्यादीदः अध्यात्मतारसार याज्ञवल्क्यशाख्यायिनीं मुक्तिकानां शुक्लयजुर्वेदगदानाम् 19 संज्ञकानाम् उपनिषदां पूर्णमदः इति शान्तिः कढवल्लि तैत्तरीयक बृहत् कैवल्यशेदाशेदरः गर्भनारायणामृतबिन्दु अमृतनाथ कालाग्निरुद्रः शूरिका सर्वसार शुकरहस्य तेजो बिन्दुः ध्यानबिन्दु ब्रह्मविद्यां योगतत्त्वदक्षिणामूर्तिः स्कन्दशारीरकयोगशिखा एकाक्षराक्षयावधूतः कठरुद्रहृदययोगकुण्डलिनी पञ्चब्रह्मप्राणाग्निहोत्रः वराहकलिसन्धरण सरस्वती रहस्यानां कृष्णयजुर्वेदगदानां 32 संज्ञकानाम् उपनिषदां सहनाववधुः इति शान्तिः केन चान्दोग्यारुणिः मैत्रायणी मैत्रेयी वज्रसूजिका योगचूडामणि वसुदेव महत् सन्न्यासाव्यक्तहुण्डिका सावित्रिः रुद्राक्षजाबालदर्शना जाबालीनां सामवेदगधानां 16 संज्ञकानाम् उपनिषदाम् आप्यायन्तु इति शान्तिः प्रश्नमुण्डकमाण्डूक्य अथर्वशिरो अथर्वशिखा ब्रह्मजाबाल नृसिंहतापिनी नारद परिव्राजक सीताशरभ महानारायण रामरहस्य रामतपनी शाण्डिल्य परमहंसव परिव्राजक अन्नपूर्णा सूर्यात्मपाशुपदं परब्रह्मं त्रिपुरातपनी देवी भावना भस्मजापाल गणपतिः महावाक्यं गोपालतपनं कृष्णं हयग्रीवं दत्तात्रयगारुडानाम् अथर्ववेदगधानां 31 संज्ञकानाम् उपनिषदां भद्रं कर्णेभिः इति शान्तिः मुमुक्षवः पुरुषाः साधरचतुष्टय सम्पन्नाः श्रद्धावन्तः सुकुलभवं श्रोत्रियं शास्त्रवात्सल्यगुणवन्तम् अकुटिलं सर्वभूतहितेरदं दयासमुद्रं सद्गुरुं विधिवद उपसंगम्य उपहारपाणयो अष्टोत्तरशता उपनिषदम् विधिवत् अधीत्य श्रवणमनन निदिध्यासनानि नैरन्तर्येण कृत्वा प्रारब्धक्षयाद् देहत्रयभङ्गं प्राप्य उपाधिविनिर्मुक्तः घटाकाशवत् परिपूर्णतां विदेहमुक्तिः सैव कैवल्यमुक्तिरिति अदैव ब्रह्मलोकास्तापि ब्रह्ममुखाद् वेदान्तश्रवणादि कृत्वा तेन सह कैवल्यं लभन्ते अध सर्वेषां कैवल्यमुक्तिः ज्ञानमात्रेण उक्त्वा न कर्मणः साङ्ख्ययोग उपासनादिभिः इत्युपनिषत् ओम इति शुक्लयजुर्वेदीय ब्राह्मण भाग अंतर्गत मुक्तिकोपनिषद
प्रथमोऽध्यायः समाप्तः। हरिः ओम् तत्सद्। ॐ नमः परमर्षिभ्यो नमः परमर्षिभ्यो नमः परमर्षिभ्यः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ओम् तत्सत्।